अहम देवी प्रसाद त्रिपाठी लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वास्तुशास्त्र विभागे आचार्यरूपेण कार्यं करोमि। अद्य विषयः अस्ति वास्तुशास्त्रस्य परिचयः। वास्तुशास्त्रं बृहत् शास्त्रम् अस्ति। आवैदिककालात् वास्तुशास्त्रस्य वर्णनं सर्वेषु वेदेषु, पुराणेषु, आगमग्रन्थेषु, ज्योतिषशास्त्रस्य संहिताग्रन्थेषु बृहद्रूपेण मिलति। वास्तुशास्त्रं वास्तविकरूपेण निवासाय या भूमिः भवति, भूमेः निवासस्य यत्र विस्तृतं समायोजनं वा विशिष्टव्याख्या यत्र भवति तदेव वास्तुशास्त्रं भवति। निवासाय उपयुक्तं स्थलं, निवासाय उपयुक्तं भवनम् इत्यस्य चर्चा यस्मिन् शास्त्रे भवति तद् शास्त्रम् अस्ति वास्तुशास्त्रम्। वास्तुशास्त्रस्य चर्चा सम्प्रति समाजे सर्वत्र दृश्यते, परन्तु वास्तविकरूपेण समाजे ये विषयाः वास्तुशास्त्रस्य जनाः उपस्थापयन्ति ते विषयाः वास्तविकरूपेण भ्रान्तियुक्ताः भवन्ति। सम्प्रति वास्तुशास्त्रं बृहत्तमं शास्त्रम् अस्ति। मुख्यरूपेण वास्तुशास्त्रे गृहस्य वर्णनं वा गृहस्य कीदृशं स्वरूपं भवेत् इत्यस्य वर्णनं मिलति। कस्य मानवस्य कृते कुत्र गृहस्य स्थापना भवेत्, कस्मिन् नगरे कस्य कृते गृहं शुभं भविष्यति, कस्य कृते कुत्र गृहस्य आवश्यकता कदा समीचीना भविष्यति इत्यस्य वर्णनं वास्तुशास्त्रे मिलति। वास्तुशब्दस्य अभिप्रायः निवासाय उपयुक्तं स्थानं भवति। यत्र प्राणिनां निवासो भवति तदेव वास्तुः। वास्तोरनेकभेदः, यथा गृहं, देवालयः, ग्रामः, पुरादयश्च। यावत्कालपुरातना मानवसभ्यता अस्ति तावदेव वास्तुविद्यापि अवलोक्यते। वास्तोः मूलभूततत्त्वानि वेदेषु, वेदाङ्गेषु, पुराणेषु, आगमग्रन्थेषु च दरीदृश्यन्ते। वास्तुशास्त्रस्य ज्योतिषकल्पाभ्यां सह घनिष्ठसम्बन्धो वर्तते। शुल्बसूत्रेषु यज्ञवेदीनां परिकल्पना अस्य शास्त्रस्य आधारशिला अस्ति। वेदोपवेदः भारतीयचिन्तनपरम्परायां वेदा एव सर्वेषां शास्त्राणाम् आदिस्रोतांसि सन्ति। वेदाः चत्वारः सर्वविदिताः: शिक्षा, कल्प, व्याकरण, निरुक्त, छन्द, ज्योतिषानि वेदाङ्गानि अपि सर्वविदितान्येव। चतुर्णां वेदानाम् अपि चत्वारः उपवेदाः, यथा ऋग्वेदस्य आयुर्वेदः, यजुर्वेदस्य धनुर्वेदः, सामवेदस्य गान्धर्ववेदः, अथर्ववेदस्य स्थापत्यवेदः उपवेदः। स्थापत्यवेदस्य अभिप्रायोऽपि निवासयोग्या स्थापना एव अस्ति। स्थापत्यं भारतीयचिन्तनपरम्परायां वास्तुशास्त्रस्य चर्चा सर्वेषु वेदेषु उपलभ्यते, परन्तु स्वतन्त्ररूपेण अथर्ववेदस्य उपवेदे स्थापत्यवेदे वास्तोः विस्तृतं वर्णनं मिलति। अनेन कारणेन आवैदिककालात् अस्य शास्त्रस्य वर्णनं वैदिकसाहित्येषु सर्वत्र उपलभ्यते। वेदस्य षडङ्गेषु अस्य शास्त्रस्य वर्णनं ज्योतिषशास्त्रान्तर्गतं निहितम् अस्ति। सर्वप्रथमं वराहमिहिरस्य बृहत्संहितायाम् अस्य शास्त्रस्य पर्याप्तचर्चा उपलभ्यते। इत एव ज्योतिषशास्त्रस्य ग्रन्थेषु
वास्तुशास्त्रस्य वर्णनम् अन्यैराचार्यैरपि कृतं। वास्तुशास्त्रस्य मानकग्रन्थेषु ज्योतिषशास्त्रस्य तथा वास्तुशास्त्रस्य मानकग्रन्थेषु वास्तुशास्त्रस्य विस्तृता चर्चा उपलभ्यते। अतो अनेन ज्ञायते यत् अनयोः द्वयोः शास्त्रयोः अन्तः सम्बन्धः घनिष्ठो वर्तते। अथर्ववेदस्य उपवेदः स्थापत्यवेदोऽस्ति। स्थापत्यवेदः एव गृह, ग्राम, नगर, राजप्रासाद, देवप्रासाद वापि कूपादीनां विन्यासस्य विधिरुपलभ्यते। षडङ्गेषु ज्योतिषशास्त्रस्य संहितास्कन्धान्तर्गतं वास्तुविद्याः वर्णनं मिलति। यथा वेदस्य षडङ्गानि व्याकरणं, कल्प, ज्योतिषं, निरुक्तः, छन्द, शिक्षा। ज्योतिषस्य त्रयो भेदः सिद्धान्त, संहिता, होरा। संहितान्तर्गतं वास्तुशास्त्रम् आगच्छति। वास्तुभिः त्रयः भेदाः मिलन्ति: स्थापत्यं, शिल्पं, चित्रं। वास्तुशास्त्रस्य मानकग्रन्थेषु ज्योतिषशास्त्रस्य विशदवर्णनं मिलति। अतः सम्राङ्गणसूत्रधारकारः कथयति यत् ज्योतिषशास्त्रं वास्तुशास्त्रस्यान्तर्गतम् अस्ति। सम्राङ्गणसूत्रधारकारेण वास्तुशास्त्रस्य अष्टाङ्गानि स्वीकृतानि। यथा सम्राङ्गणसूत्रधारकारेण कथितं वास्तुशास्त्रस्य अष्टाङ्गानि: सामुद्रं गणितं चैव, ज्योतिषं छन्द एव च, शिराज्ञानं तथा शिल्पं, यन्त्रकर्म विधिस्तथा। एतान्यङ्गानि जानीयात् वास्तुशास्त्रस्य बुद्धिमान्, शास्त्रानुसारेणाविद्यः लक्षणानि च लक्षयेत्। वास्तुशास्त्रस्य अष्टाङ्गानि यथा सामुद्रं, गणितं, ज्योतिषं, छन्दः, शिराज्ञानं, शिल्पं, यन्त्रकर्म विधिश्च। ज्योतिषशास्त्रस्य संहिताविभागे वास्तुशास्त्रस्य वर्णनं मिलति। ज्योतिषशास्त्रं कालविधानशास्त्रम्। अतः कालस्य विविध विचारणीयपक्षाणां चर्चा ज्योतिषशास्त्रे एव भवति। परन्तु कालः तु देशसापेक्षो भवति। देशस्य दिशश्च ज्ञानं वास्तुशास्त्रं करोति। अतः दिग्देशकालानां परस्परसापेक्षत्वेन वास्तुशास्त्रस्य समावेशः ज्योतिषशास्त्रे अभवत्। मानवीयजीवनस्य विविध शुभाशुभपक्षाणां वैदिककालादेव सूक्ष्मातिसूक्ष्मविचारः ज्योतिषशास्त्रमेव करोति। अस्मिन् शास्त्रे एव मानवस्य जीवनस्य विविध शुभाशुभपक्षाणां सम्यक् विचारार्थं सर्वाधिकप्रयासो भवति। वास्तोः कालस्य वैशिष्ट्यं ज्योतिषशास्त्रं कालविधानशास्त्रम् अस्ति। कालस्य अनन्तरं दिशः ज्ञानं भवति। दिक्कालयोः पूर्वं देशस्य ज्ञानम् आवश्यकं भवति। देशज्ञानं विना दिक्कालयोः ज्ञानं भवितुं शक्यते। यतोहि दिक्कालो पिण्डसापेक्षो देशसापेक्षो वा स्तः। अतः सर्वप्रथमं देशस्य विचारं कृत्वा कालस्य विचारः कर्तव्यः। यतोहि सर्वकार्यार्थसिद्धेः कालः एव कारणं भवति। कालः एव सर्वेषां प्राणिनां जीवानां वा शुभाशुभफलप्रदो भवति। अतः कालस्यातिक्रमणं कदापि न कर्तव्यम्। अनेन दोषः द्रव्यहानिश्च भवति। विशेषतः देवानां, देवीनां, विप्रादीनां च प्रसादभवनारम्भे, स्तम्भस्थापनकर्मणि, द्वारस्थापनवेलायां, भवनानां प्रवेशने वापि तटाकनिर्माणे, गोपुरारम्भकर्मणि, विमानमण्डपाराम गर्भगेहनिर्माणे च कदापि कालस्यातिक्रमणं न कर्तव्यम् इति। कालस्य महत्त्वं प्रदर्श्य स्ववास्तुशास्त्रे विश्वकर्मणा निगदितं यत् आदौ कालं परीक्षेत सर्वकार्यार्थसिद्धये, कालो हि सर्वजीवानां शुभाशुभफलप्रदः। कालातिक्रमणे दोषो द्रव्यहानिश्च जायते, देवानामपि देवीनां विप्रादीनां विशेषतः। प्रसादभवनारम्भे, स्तम्भस्थापनकर्मणि, द्वारस्थापनवेलायां, भवनानां प्रवेशने वापि तटाकनिर्माणे, गोपुरारम्भकर्मणि, विमानमण्डपाराम
गर्भगेभो धृतो तथा कालं शुभं परीक्षेत मंगलावाप्तिसाधकं देशभेदेन कालोपि भिन्नतां प्रतिपद्यते। इष्टिकान्यसनं सस्तं शुभकाले विशेषतः तस्मात् सर्वप्रयत्नेन शुभं कालं न लङ्घयेत्। कालस्यानन्तरं वास्तु दिग्निर्धारणस्य महत्त्वं वा दिग्निर्धारणस्य अपि सर्वाधिक आवश्यकता भवति। अतः अस्मिन् सन्दर्भे ध्रुवः दिग्ज्ञानसाधनस्य मुख्यहेतुः भवितुं शक्नोति। यतोहि ध्रुवः स्थिरबिन्दुः अस्ति, न तु ध्रुवतारकः इति सर्वे जानन्त्येव। ध्रुवतारकयोर्मध्ये स्वल्पान्तरम् अस्ति। सम्प्रति दिग्ज्ञानस्य यन्त्रं कम्पास इत्यपि ध्रुवमेव निर्दिशति। ज्योतिषशास्त्रे दिशः साधनं शङ्कोच्छाया भवति। सूर्योदय समये शङ्कोच्छाया सर्वाधिका, स्पष्टस्थानीय मध्याह्ने च शङ्कोच्छाया न्यूनतमा भवति। सूर्योदयास्त समये शङ्कोच्छाया सर्वाधिकः, स्पष्टस्थानीय मध्याह्ने च शङ्कोच्छाया न्यूनतमा भवति। मध्याह्नकाले शङ्को न्यूनतमा छाया याम्योत्तरा भवति। विश्वद्वृते विश्वद्दिने शङ्कोच्छाया मध्याह्ने शून्यं भवति। सौम्याक्षांशदेशेषु क्रान्तितो अधिका, अक्षांशदेशेषु छाया उत्तरा। क्रान्तितः च न्यूनक्षांशदेशेषु छाया दक्षिणा भवति। यथा एव याम्यगोलेऽपि भवति। अत्र यदि क्रान्तितो अधिका अक्षांशाः स्युः तर्हि छाया दक्षिणगा, परन्तु यदि क्रान्तितो अक्षांशाः न्यूना स्युः तर्हि उत्तरदिशि छाया भवति इति। सर्वत्र सर्वेषु अक्षांशदेशेषु स्पष्टस्थानीय मध्याह्ने शङ्कोच्छाया सदा याम्योत्तरा भवति। तत्र एका याम्योत्तररेखा कार्या। याम्योत्तररेखोपरि या रेखा लंबरूपा सा एव वास्तविकी पूर्वापररेखा भवति। शङ्कोच्छायया एव सर्वेषु वास्तुशास्त्रस्य ग्रन्थेषु दिग्ज्ञानस्य विस्तृतं वर्णनं विवेचनं च मिलति। कालानुरूपं वास्तुशास्त्रे दिग्निर्धारणम् अपि महत्त्वपूर्णम् अस्ति। विशेषतः देवप्रसादे, राजप्रासादे, सदने, अलिन्दे, द्वारस्थापने, यज्ञकुण्ड निर्माणे विना दिग्निर्धारणेन निर्माणकर्तुः कुलनाशोऽपि भवितुं शक्यते। अस्मिन् प्रसङ्गे वृद्धनारदः कथयति, प्रसादे, सदने, लिन्दे, द्वारे, कुण्डे विशेषतः दिग्मूढे कुलनाशः स्यात्, तस्मात् संसादयेत् दिशः। प्रथमं सुसमे क्षेत्रे प्राचीं संसादयेत् स्फुटं सिद्धान्तोक्तप्रकारेण, ततो निष्पादयेत् गृहम्। अनन्तरं वास्तुशब्दस्य को अर्थः भवति? अयं शब्दः वस् निवासे धातुना सह तृणप्रत्ययनेन निष्पन्नो भवति। वास्तुशब्दस्यार्थः निवासयोग्यं स्थलं, भूखण्डं, गृहं वा भवति। वेदेषु वास्तुपदस्यार्थः निवासः, गृहं वा भवति। अथर्ववेदे सुवास्तुशब्दः शोभनगृहस्य कृते तथा अवास्तुशब्दः गृहाभावस्य कृते प्रयुज्यते। यजुर्वेदीय संहितासु वास्तुशब्दस्यार्थः यज्ञवास्तु भवति। आपस्तंभ, स्रोतसूत्र, पारस्कर गृहसूत्र आदि ग्रंथेषु वास्तोरर्थः सामान्यतया आवासः एव विद्यते, परन्तु कौशिक गृहसूत्रे वास्तुशब्दः मृतकानां संस्कारस्थलस्य बोधको भवति। रामायणे महाभारते च वास्तुशब्दः भवननिर्माणस्य बोधकोऽपि अस्ति। पुराणेषु विशेषतया मत्स्यपुराणे देवानां निवासः अर्थात् मन्दिरमेव वास्तुसंज्ञया व्यवह्रियते। यथा निवासात् सर्वदेवानां वास्तुरीत्या विधीयते। कौटिल्यस्य अर्थशास्त्रे वास्तुशब्दः गृह, क्षेत्र, आराम, सेतुबन्ध, तडागादयः तथा चेतेषाम् आधारभूमि भवति। अस्य शब्दस्यार्थः कामिकातन्त्रे विमानप्रासादादिभवनानि, अपराजितपृच्छायां ग्रामनगरादयः, मयमते भूमिः, मानसारे देवमनुष्याणां भवनानि भूमिश्च भवति। ऋग्वेदे गृहस्यार्थे
वास्तु शरण शर्म क्षय वरुथ्य सदन दुरोणमित्यादीनां प्रयोगः प्राप्यते। यजुर्वेदे वास्तोः प्रयोगः प्रायः यज्ञार्थं कुण्डमण्डपनिर्माणे मिलति। अथर्ववेदस्य शालासूक्तेषु भवननिर्माण वर्णनं स्पष्टतया दृश्यते। सत्पथब्राह्मणे यज्ञादीनां प्रसंगे चितिवर्णनम् इष्टिकानिर्माणं तथा च इष्टिकानां प्रमाणादीनां वर्णनमपि विस्तृतरूपेण उपलभ्यते। स्रोतसूत्र गृहसूत्रेषु वास्तुशब्दस्य प्रयोगः सर्वाधिकरूपेण प्राप्यते। स्रोतसूत्र गृहसूत्रेषु वास्तुशब्दस्य प्रयोगः सर्वाधिकरूपेण प्राप्यते। यज्ञवेदीनां निर्माणे शुल्बसूत्राणां विशिष्टं स्थानं विद्यते। शुल्बशब्दस्यार्थः मापनकर्मणि प्रयुक्तसूत्रं रज्जु वा भवति। वेदी निर्माणे आकृतिमापनम् इष्टिकामापनम् इत्यादीनि सर्वाणि मापनकार्याणि शुल्बेन रज्जुना वा सिद्ध्यन्ति। यज्ञवेदी निर्माणकर्मणि बौधायन आपस्तंभ कात्यायन शुल्बसूत्राणां योगदानं महत्वपूर्णम् अस्ति। सांख्यायन पारस्कर आश्वालयन गृहसूत्रेषु भूमिचयनं भूशोधनं भूमिपूजनम् इत्यादीनां विषयाणां वर्णनं मिलति। वेदेषु वास्तुः वर्णनं वैदिक संहितासु वास्तुशब्दस्य प्रचुर सामग्री उपलभ्यते। यथा धार्मिक कर्मकाण्डे यज्ञवेदीनां निर्माणम् इष्टिकानां नामानि तेषां प्रकारः प्रयोगश्च जनोपयोगी वास्तुषु प्रासाद राजप्रासाद जनगृहादीनां निर्माणस्य चर्चा मिलति। पशूनाम् उपयोगाय अपि तत्र सदनानां प्रयोगो मिलति। तत्र वर्णनं मिलति यत् वैदिकार्याः कृषकाः पशुपालनार्थं पशूनाम् अनुकूलतायै अरण्यानां मध्ये स्थितग्रामेषु निवसन्ति स्म। ऋग्वेदे ग्रामशब्दस्य प्रयोगोऽपि बहुषु स्थलेषु मिलति। पाषाणे निर्मितदुर्गाणां वर्णनम् अस्मै नाम्नः तथा लोहनिर्मितपुराणां वर्णनम् आयसीपु इति नाम्नः मिलति। ब्राह्मणग्रन्थेषु वर्णितानां पुरी पुरं पु इत्यादीनां वर्णनं तत्कालीनवास्तोः उन्नतस्थितेः सूचकाः सन्ति। ऋग्वैदिकार्याणां जीवनं सुखमयं सन्तुष्टञ्चासीत्। तत्र एकस्मिन् स्थाने सहस्रस्थाणुभिः निर्मितभवनस्य उल्लेखः मिलति यत्र नृपः निवसति स्म। गृहसूत्रेषु उल्लिखिते गृहप्रवेशे वास्तोस्पतेः पूजनेन ज्ञानं भवति यत् वास्तोस्पतिः गृहरक्षकदेवोऽस्ति। अस्य देवस्य प्रार्थनायां निरोगता धनसम्पत्ति पशुसम्पत्तीनां प्रार्थनया इतर योगक्षेमयो अपि याचना अस्ति। यथा पायिक्षेमे उत योगे वरं नः। अनन्तरं वेदेषु गृहस्य नामानि अपि बहूनि मिलन्ति। यथा ऋग्वेदे निवासार्थं गृहस्य 30 नामानि मिलन्ति। यथा गृहं गयः पस्त्यं दुरोणं दुर्यः दम ओकः योनिः धाम्न निवेशनं वस्ति छर्दिश वर्ति वेश्मन् वरुथं शरणं वास्तु शर्मन् सदनं सदस् सदं हर्म्य विदथ्य गुहा उरुस्तं क्षयः अया स्वसराणि अज्य छाया च। अनेन प्रकारेण निघण्टोऽपि गृहस्य 22 पर्यायाः मिलन्ति। यथा गयः क्रीदरः गर्तः हर्म्यः अस्तं पस्त्यं दुरोणेः नीलं दुर्या स्वराणिः अयः दये कृतिः योनिः सदं शरणं वरुथं छर्दि छदिः छाया शर्म अज्म च। अथर्ववेदेऽपि वास्तुरचनायाः उल्लेखो मिलति। तत्र वंशादिभिः निर्मितानां स्तम्भानां वर्णनं पर्णकुटी निर्माणे विस्तृत भवननिर्माणे च मिलति। तत्र भवनाङ्गरूपे गोष्ठीशाला भण्डारशाला
आंतरिकशाला, यज्ञशाला, अतिथिशालादीनां वर्णनं बहुषु स्थलेषु दृश्यते। वास्तुशास्त्रे वास्तुपुरुषस्य कल्पना अस्ति। कीदृशम् अस्ति वास्तुपुरुषम्? अथ वास्तुपुरुषः हिन्दुसंस्कृतौ देवपूजाया विधानम् अस्ति। अत्र प्रत्येकं वस्तुनि पिण्डे वा देवत्वस्य परिकल्पना एव हिन्दुसंस्कृतेः एका उदात्तभावना अस्ति। अस्यां संस्कृतौ साकार निराकारौ द्वौ पूजाविधानौ स्तः। वैदिकसाहित्यानुसारं वास्तोस्पतिः साक्षात् परमात्मनः नामान्तरमेव, यतो हि ते एव विश्वब्रह्माण्डरूपिणः वास्तुनो अधिपतयः सन्ति। आगमपुराणानुसारं वास्तुपुरुषः एक आधारभूतः उपदेवोऽस्ति। येषामुपरि एव ब्रह्मा इन्द्रादयः लोकपालसहिता पञ्चचत्वारिंशद्देवा प्रतिष्ठिताः सन्ति। ते देवाः वास्तुनः परितः कल्याणमिच्छन्ति। पुराणेषु वास्तुपुरुषस्य प्रादुर्भावस्य एका कथा मिलति, सर्वे जानन्त्येव। तत्र अन्धकासुरस्य वधस्य समये भगवतः शङ्करस्य ललाटात् भूमौ एकः श्वेतबिन्दुः अपतत्। तस्मात् बिन्दोः एकः विशालाकृतिवान् पुरुषः प्रकटितो अभवत्। तेन अन्धकासुरस्य रक्तपानं कृतं, परन्तु सः तृप्तः नाभवत्। बुभुक्षया व्याकुलं भूत्वा ब्रह्माण्डनायकं भक्षणार्थं स उद्यतो अभवत्। तदा सर्वे देवैः तं गृहीत्वा अधोमुखं भूमौ निविश्य वास्तुपुरुषस्य रूपे तस्य प्रतिष्ठा कृता। यथोक्तं संग्रामे रन्ध रुद्रयोश्च पतितः स्वेदे महे क्षाक्षितो तस्मात् भूतमभूत् च भीतिजननं ध्यावा पृथिव्योर्महत् तद्देवे सहसा निगृह्य निहितं भूमौ वधो वक्त्रकं देवानां वचनाच्च वास्तुपुरुषस्तेनेव पूज्यो बुधै। वास्तविक रूपेण अस्मिन् कथानके सृष्टे आरम्भकालस्य कथा दृश्यते वा अस्मिन्नेव कथा प्रसंगे सृष्टे आरम्भः कथं भवति वा सृष्टे आरम्भे कीदृशी स्थितिः अस्ति तस्य वर्णनम् अत्र विशेषरूपेण मिलति। अर्थात् सृष्टे आरम्भकालः अस्ति। अत्र विचारणीयोऽस्ति यत् कोऽस्ति शिवः। शिवः विश्वकल्याणपरकदेवोऽस्ति। येषां ललाटात् श्वेतबिन्दुः भूमौ अपतत्। यस्य अभिप्रायोऽस्ति यत् ललाटात् श्वेतरूपे ऊर्जा निःसृता। भूमौ पतनानन्तरम् ऊर्जा प्रकाशरूपे परिणता अभवत्। प्रकाशकिरणैः अन्धकारस्य नाशो अभवत्। अन्धकारः एव अत्र अन्धकासुरोऽस्ति। यथा यथा प्रकाशकिरणः प्रसरन्ति तथा तथा अन्धकारः दूरं प्रति गच्छति। अयम् आसीत् सृष्टे आरम्भकालः। उत्तरोत्तरम् ऊर्जायाः वृद्धेः कारणात् प्रकाशरूपे स्थिता ऊर्जा विशाल विकरालरूपं धारयित्वा विश्वं भक्षणाय उद्यता अभवत्। अस्यानन्तरं देवाः प्रकाशरूपपिण्डानि ताम् ऊर्जां स्थिरीकृत्य सृष्टिरूपे परिणता अभवन्। अनन्तरं गृहस्थस्य कृते गृहस्य महत्त्वं किमस्ति, अर्थात् गृहस्य महत्त्वं कीदृशं, किमर्थं गृहस्य निर्माणम् आवश्यकं गृहस्थस्य कृते भवति। सर्वेषाम् आश्रमाणाम् आश्रय आश्रमः गृहस्थाश्रमः एव अस्ति। समाजं प्रति सर्वाधिकं महत्त्वपूर्णं दायित्वं गृहस्थाश्रमस्य एव सिद्ध्यति। गृहे स्थितः गृहस्थो भवति। अतः गृहं विना गृहस्थस्य कार्याणि न सिद्ध्यन्ति। पुरुषार्थचतुष्टयसिद्धये गृहस्थस्य कृते एकस्य शुभवास्तु गृहस्य वा आवश्यकता भवति। यथा भविष्यपुराणे वर्णनं मिलति यत् गृहस्थस्य क्रिया सर्वा न सिद्ध्यन्ति गृहं विना, यतः तस्मात् गृहारम्भः कर्म चात्र विधीयते। गृहस्थस्य सर्वा क्रिया स्वगृहे एव सिद्ध्यति, न तु परगृहे। परगृहे कृतायाः सर्वायाः शुभस्रोतस्मार्थक्रियायाः शुभफलं न मिलति। कस्मिन्नपि स्थाने कृतायाः स्रोतस्मार्थक्रियायाः शुभफलं भूमेरधिपतिं प्रति गच्छति। अतः चतुर्वर्गफलप्राप्त्यर्थं गृहस्थस्य कृते
एकस्य गृहस्य आवश्यकता सर्वाधिकरूपेण भवति। प्रसङ्गेऽस्मिन् पुनः अत्र एकम् औचित्यपूर्णं वर्णनं भविष्यपुराणे मिलति। यथा परगेः कृता सर्वा स्रोतस्मार्तक्रियासु वा न सिद्ध्यन्ति यतः तस्मात् भूमिश फलमश्नुते। वास्तुशास्त्रस्य आचार्यः प्रायः वैदिकोत्तरसंहिता साहित्येषु वास्तुशास्त्रस्य वर्णनं विविधेषु प्रसङ्गेषु दरीदृश्यते। पुराणेषु वास्तुशास्त्रस्य वर्णनं बहुषु स्थलेषु विस्तृतरूपेण मिलति। प्रायः मत्स्य, वराह, ब्रह्मवैवर्त, स्कंध, अग्नि, देवी भागवत, गरुड़, श्रीमद्भागवत, कल्की, भविष्योत्तर, विष्णुधर्मोत्तर पुराणेषु वास्तुशास्त्रस्य विस्तृता चर्चा उपलभ्यते। एतेषु अपि मत्स्य, स्कंध, गरुड़, अग्नि, भविष्य पुराणेषु अस्य शास्त्रस्य मूलभूतसिद्धान्तानां नियमानां च विस्तृतं वर्णनं मिलति। सहस्रवर्षेभ्यो अस्माकम् आचार्याः अस्य शास्त्रस्य विकासाय प्रयत्नशीला आसन् सन्ति च। मत्स्यपुराणानुसारं भृगु, अत्रि, वसिष्ठ, विश्वकर्मा, मय, नारद, नग्नजित्, विशालाक्ष, पुरंदर, नंदीश, शौनक, गर्ग, वासुदेव, अनिरुद्ध, शुक्र, बृहस्पति, अश्विनी कुमारै अस्य शास्त्रस्य विस्तृता व्याख्या कृता। यथोक्तम् आचार्येण भृगुरत्र वसिष्ठश्च विश्वकर्मा मयस्तथा नारदो नग्नजिच्चैव विशालाक्षः पुरंदरः ब्रह्मा कुमारो नंदीश शौनको गर्ग एव च वासुदेवो अनिरुद्धश्च तथा शुक्र बृहस्पति। अष्टादशे ते विख्याता वास्तुशास्त्रोपदेशकाः। मत्स्यपुराणानुसारं वास्तुशास्त्रस्य 18 प्रवर्तकाः सन्ति, परन्तु अग्निपुराणे वास्तुशास्त्रस्य प्रवर्तकानां संख्या 25 तथा च मानसारे 22 वर्तते। वास्तुशास्त्रस्य उपदेशकेषु बहवो वैदिक ऋषयः सन्ति। भारतीय वास्तुशास्त्रस्य परम्परायां 2 प्रख्यातो आचार्यो स्तः विश्वकर्मा मयश्चेति। विश्वकर्मा देवानां शिल्पी, मयश्चासुराणां शिल्पी आसीत्। महाभारते स्थपते मयस्य च शिल्पकौशलं दृश्यते। तत्र ते पाण्डवानां कृते एतादृशं सभाभवनं निर्मितं यत्र जलाशयः स्थलरूपे, स्थलं च जलाशयरूपे दृष्टिगोचरं भवति स्म। ब्राह्मणग्रन्थेषु नागानां वर्णनं मिलति। नागाः अत्यन्तकुशलिनः शिल्पिनः आसन्। नग्नजित् तेषां नृपः आसीत्। नग्नजितैः विरचितं चित्रलक्षणं भारतीयचित्रकलायाः प्राचीनतमो ग्रन्थोऽस्ति। अनेन स्थापत्यस्य वास्तुशास्त्रस्य वा प्राचीनत्वं सिद्ध्यति। स्थापत्यं नामोपवेदः कालान्तरे वास्तुशास्त्रं शिल्पशास्त्रं वा इति नाम्ना प्रथितः बभूव। यथा प्रसङ्गेऽस्मिन् प्रशंसां कुर्वन् स्ववास्तुशास्त्रे विश्वकर्मणा कथितं यत् प्रसादान् मया ज्ञातं वास्तुशास्त्रम् इदं ततं शास्त्रेणानेन सर्वस्य लोकस्य परमं सुखं चतुर्वर्गफलप्राप्ति शलोकश्च भवेद्ध्रुवं शिल्पशास्त्रपरिज्ञानान् मर्त्योऽपि सुरतां व्रजेत् परमानन्दजनकं देवानामिदमीरितं शिल्पं विना नहि जगत् त्रिषु लोकेषु विद्यते। जगद् विना न शिल्पञ्च वर्तते वासव प्रभो अतो लोकेषु सर्वेषु शिल्पं बहुविधं ततं ग्रामाणां पुरीणां च लक्षणं बहुधा स्मृतं। भवद्भिः श्रुतं वास्तुशास्त्रस्य सर्वत्र चर्चा उपलभ्यते। विशेषरूपेण वर्णनम् अस्माभिः श्रुतं वेदेषु, पुराणेषु, आगमग्रन्थेषु, अन्यत्र सर्वत्र वास्तुशास्त्रस्य चर्चा मिलति। वास्तुशास्त्रस्य चर्चा आवैदिककालात् भवति, परन्तु अनन्तरं ज्योतिषशास्त्रस्य संहितास्कन्धे वास्तुशास्त्रस्य चर्चा मिलति। वास्तविकरूपेण सम्प्रति ज्योतिषशास्त्रस्य प्रमुखाङ्गत्वेन वास्तुशास्त्रं प्रचलितम् अस्ति, परन्तु
प्राचीनकाले वास्तुशास्त्रं समाजे प्रख्यातम् आसीत्। यथा वास्तुशास्त्रस्य वर्णनं ऋग्वेदेपि मिलति, यजुर्वेदेपि मिलति, अथर्ववेदे तु स्थापत्यवेदोऽस्ति। स्थापत्यवेदे वास्तविकरूपेण वास्तुशास्त्रस्य चर्चा मिलति। स्थापत्यवेदानन्तरम् अर्थात् मानवस्य कृते सर्वप्रथमं गृहस्य आवश्यकता भवति। गृहस्य अनन्तरमेव वस्तूनाम् आवश्यकता मानवस्य कृते भविष्यति। अर्थात् कुत्र निवासः भवेत्, कीदृशं निवासः भवेत्, कथं सुखमयं निवासः भवेत् इत्यस्य चर्चा वास्तुशास्त्रे मिलति। इत्यस्य कृतेव आचार्यैः वास्तुशास्त्रस्य पृथक्त्वेन स्थापना कृता।